नारायणीयम् अद्वयः 16 चतुर्थस्कन्धपरिच्छेदः नरनारायणावतारवर्णनं दक्षयागवर्णनं च वसन्ततिलका दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे उपेन्द्राय नमः मूर्तिर्हि धर्मगृहिणी सुशुभे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुः सुरौघाः वामनाय नमः दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं रांशवे नमः अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रौ तते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् अमोघाय नमः कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिकैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वायाथ जगदे मृदुहासभाजा शुचये नमः भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं त्विहज्जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः ऊर्जिताय नमः सम्मोहनाय मिलितामदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्व शमनीं पुनरुर्वशीं ताम् अतीन्द्राय नमः दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरोऽवतारात् त्वत्तोदिको वरद कृष्णतनुस्त्वमेव सङ्ग्रहाय नमः दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धसभवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् सर्गाय नमः क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षो देवप्रसादितहराधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेशा धृतात्मने नमः इति 16 दशकं समाप्तं। नारायण नारायण नारायण।